Chapter 17, Sloka 26. सद्भावे साधुभावे च, सद्भावे साधुभावे च, सद्भावे साधुभावे च, सदित्येतत् प्रयुज्यते, सदित्येतत् प्रयुज्यते, सदित्येतत् प्रयुज्यते, सद्भावे साधुभावे च, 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 सदित्येतत् प्रयुज्यते। प्रशस्ते कर्मणि तथा, प्रशस्ते कर्मणि तथा, प्रशस्ते कर्मणि तथा, सच्चब्दः पार्थ युज्यते, सच्चब्दः पार्थ युज्यते, सच्चब्दः पार्थ युज्यते। प्रशस्ते कर्मणि तथा, सच्चब्दः पार्थ युज्यते, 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 प्रशस्ते कर्मणि तथा, सच्चब्दः पार्थ युज्यते। सद्भावे साधुभावे च, सदित्येतत् प्रयुज्यते, प्रशस्ते कर्मणि तथा, सच्चब्दः पार्थ युज्यते। Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.